नमस्ते सम्प्रति वार्ताः श्रूयन्तां प्रवाचकः डॉक्टर मारार्जी। विदेशयात्रिकाणां कृते वस्तूनाम् आनयने न्यूनीकरणं प्रख्याप्य एयर इंडिया एक्सप्रेस विमानसङ्घः अस्मिन् वर्षे जनवरी मासस्य 16 दिनात् आरभ्य मार्च मासस्य 10 दिनं यावत् UAE, सऊदी, ओमान, कुवैत, खत्तर, बहरीन प्रभृतिभ्यः राष्ट्रेभ्यः भारतं प्रति आगच्छतां यात्रिकाणां कृते एव न्यूनीकरणं भविष्यति। एतद्द्वारा साधारणरीत्या अनुवदनीय 30 किलो वस्तुभारात् उपरि परिमितमूल्ये 5 किलो प्रभृति 10 किलो भारं यावत् वस्तूनि आनयितुं शक्यन्ते। एयर इंडिया एक्सप्रेस वेबसैट, मोबाइल आप्, इतर आरक्षणमार्गैश्च चीटिका सम्पादितानां कृते एव प्रस्तावः लभ्येत। सऊदी राष्ट्रस्य किङ्ग् अब्दुल्ला अजीज़ अन्ताराष्ट्रविमानपत्तनम् ऐतिहासिकविजयम् अलभत। इदं प्रथमतया एव व्योमगतागतस्य आरम्भात् परम् ईदृश ऐतिहासिकविजयं विमानपत्तनस्थानम् अवाप। 25-द्विसहस्रतमे वर्षे विमानपत्तनं 53.4 ലക്ഷം यात्रिकान् वहन्तः सन् ईदृशस्य लब्धेः पश्चात् यात्रिकानां संख्यायां लोकानां बृहत्तमविमानपत्तनेषु प्रथमगणनारूपेण स्थानं च अलङ्कार। 24-द्विसहस्रतमवर्षमपेक्ष्य अस्मिन् वर्षे आहत्य विमानसेवनसङ्ख्याः 10,000,000-2,00,000 अजायन्त। अतीतवर्षात् अपेक्षया 12% वर्धना यात्रासेवनविषये रेखाङ्किता च। धन्यवादः।